3:40 सर्गः श्रीराम जय प्रकटनम्। ततः स किङ्करान् हत्वा हनुमान् ध्यानमास्थितः। मनं भग्नं मया चैत्य प्रासादौ न विनाशितः। तस्मात् प्रासादमप्येवम् इमं विध्वंसयाम्यहम् इति सञ्चिन्त्य मनसा हनुमान् दर्शयन् बलम् चैत्यप्रासादमाप्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह कपिश्रेष्ठो हनुमान् मारुतात्मजः। आरुह्य गिरिसङ्काशं प्रासादं हरियूथपः बभौ सुमहातेजाः प्रतिसूर्य इवोदितः। सम्प्रधृष्य च दुर्धर्षं चैत्य प्रासादमुत्तमम् हनुमान् प्रज्वलल्लक्ष्म्यां पारियात्रोपमोऽभवत्। स भूत्वा सुमहाकायः प्रभावान् मारुतात्मजः उच्चमास्फोटयामास लङ्कां शब्देन पूरयन्। तस्या स्फोटितशब्देन महता श्रोत्रघातिना वेतुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः। अस्त्र विजयतां रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। कौसलेन्द्रस्य दासोऽहं रामस्याक्लिष्टकर्मणः निहन्ता शत्रुसैन्यानां हनुमान् मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। दर्शयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं गमिष्यामि समृद्धार्थो निशतां सर्वरक्षसाम्। एवमुक्त्वा विमानस्थ चैत्यस्थान् हरियूथपः अनाथभीमनिह्रादो रक्षसां जनयन् भयम्। तेन शब्देन महता चैत्यपाला शतं ययुः गृहीत्वा विविधानस्त्रान् रासान् खड्गान् परश्वधान्। विसृजन्तो महाकाया मारुतिं पर्यवारयन् विचित्राभिः गदाभीते परिगैकाञ्चनाङ्गदैः। आजघ्नुर्वानरश्रेष्ठं बाणैश्चादित्यसन्निभैः आवत्त इव गङ्गाया तोयस्य विपुलो महान्। परिक्षिप्य हरिश्रेष्ठं स बभौ रक्षसां गणः ततो वातात्मजक्रुद्धो भीमरूपं समास्थितः। प्रासादस्य महान्तस्य स्तम्भं हेमपरिष्कृतम् उत्पाटयित्वा वेगेन हनुमान् पवनात्मजः तदस्तं भ्रामयामास शतधारं महाबलः। तत्र चाग्निसमभवत् प्रासादश्चाप्यदह्यतां दह्यमानं ततो दृष्ट्वा प्रासादं हरियूथपः स राक्षसशतं हत्वा वज्रेणेन्द्र इवासुरान्। अन्तरिक्षे स्थितः श्रीमान् इदं वचनम् अब्रवीत् मादृशानां सहस्राणि सृष्टानि महात्मनां बलिनां वानरेन्द्राणां सुग्रीववशवर्तिनाम् अटन्ति वसुधां कृत्स्नां वयमन्ये च वानराः दशनागबलाः केचिद्दशगुणोत्तराः केचिन्नागसहस्रस्य बभूवुस्तुल्यविक्रमाः सन्ति चौघबलाः केचिद्वायुबलोपमाः वैनतेयबलाः केचिद्वायुबलोपमाः। ईदृग्विधैस्तु हरिभिर्वृतोदन्तनखायुधैः शतैशतसहस्रैश्च कोटिभिरयुतैरपि आगमिष्यति सुग्रीवः सर्वेषां वो निषूदनः। नेयमस्ति पुरी लङ्का न यूयं न च रावणः यस्मादिक्ष्वाकुनाथेन बद्धं वैरं महात्मनः। इति श्रीमद् रामायणे सुन्दरकाण्डे 3:40 सर्गः।